ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिकथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे चतुष्षष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुष्षष्टितमे पाठे सर्वादौ अस्माभिः इति परमैश्वर्ये इति धातुः पठितः। तस्य इन्दति इन्दाञ्चकार इत्यादीनि रूपाणि दृष्टानि। ततः बिदि अवयवे पवर्गतृतीयादिः यः भवति धातुः तस्य बिन्दति बिन्दतः बिन्दन्ति इत्यादीनि रूपाणि दृष्टानि। अवयवं करोति इति च अर्थः निष्पन्नस्य बिन्दति इति क्रियापदस्य भवति। ततः अत्रैव भिदि इत्यपि पाठान्तरमस्ति इत्यपि श्रूयते इति ग्रन्थकारेण उक्तम्। ततः गडिवदनैकदेशे इति अग्रे धातुः पठितः। गण्डति जगण्ड इत्यादीनि रूपाणि अस्य धातोः साधितानि। ततः अति अदि इत्यतः आरभ्य ये पञ्चधातवः सन्ति ते तिङ्विषयाः न भवन्ति इति काश्यपाचार्यः कथयति। एतदर्थं तत्र मूले उक्तम् अन्तत्यादयः पञ्चैते न तिङ्विषयाः इति काश्यपः। अन्ये तु तिङन् अपि इच्छन्ति इति तत्र पठितम्। ततः अणिति कुत्सायाम् इति धातुः अग्रे पठितः अणोपदेशः। तस्य च निन्दति निन्दतः निन्दन्ति निनिन्दनन्दिता इत्यादीनि रूपाणि साधितानि। ततः टुनदि समृद्धौ इति धातुः पठितः। तत्र टु इत्यस्य इदसंज्ञार्थम् आदिनीटुटवः इति सूत्रम् आरब्धम्। सूत्रस्य उपदेशे धातोः आद्याः नाम के टुडवः इतः स्युः नाम इतसंज्ञकाः स्युः इति तत्र उक्तम्। नन्दति नन्दतः नन्दन्ति ननन्द नन्दिता नन्दिष्यति इत्यादीनि रूपाणि दृष्टानि। आशीर्लिङ्गि तु तत्र इदित्वात् न लोपः न प्रवर्तते इति उक्तवान् मूले नाम स्मारितवान् मूले ग्रन्थकारः। तदनन्तरं चदि आह्लादे इति धातुः पठितः। चन्दति चचन्द इति। ततः त्रदि चेष्टायाम् इति अग्रे धात्वन्तरं पठितं। त्रन्दति तत्रन्द इत्यादीनि रूपाणि तस्य पठितानि। ततः कलिक्रदि क्लदि आह्वाने रोदने च इति अन्यद्धातुत्रयं पठितं। तस्य क्रमशः कन्दति क्रन्दति क्लन्दति चकन्द चक्रन्द चक्लन्द इत्यादीनि रूपाणि तत्तद्लकारे अस्माभिः पठितानि। ततः क्लिदि परिदेवने इति धातुः पठितः। अस्य क्लिन्दति चिक्लिन्द क्लिन्दित क्लिन्दिष्यति क्लिन्दतु इत्यादीनि अपि रूपाणि तत्तद्लकारे साधितानि इति तत्र त्रिसप्ततितमं धातुं यावत् वयं पठितवन्तः। अधुना अग्रिमः पाठः आरब्धव्यः, परन्तु ततः पूर्वं व्याख्यायाः काः पङ्क्तयः गतपाठस्य अन्ते पठिताः पौर्वापर्यसम्बन्धस्थापनाय
ताः पङ्क्तीः पठामि। तत्र चदीति इति त्वान्नुमित्याह चन्दतीति, एवं खलु। ततः तृतीति अदुपदोऽयम् इति त्वान्नुमित्याह त्रन्दतीति, क्रदि क्लदीति अदुपधौ क्लिदिपरिदेवने इति अनुदात्तेत्सु पठितस्य इह पाठः परस्मैपदार्थः इति एतावन्तः विषयाः गते पाठे अस्माभिः पठिताः। सम्यक्। इदानीं ये पूर्वम् आरब्धाः अस्माभिः 38 धातवः परस्मैपदिनः इत्युक्त्वा, एवं खलु। तत्र अथ 38 वर्गीयान्ताः परस्मैपदिनः, एवं खलु। तस्य नाम तेषाम् 38 धातूनाम् अन्तिमः धातुः अधुना अत्र पठ्यते, नाम परस्मैपदीषु। एवञ्च भुवादिप्रकरणस्य अस्माकं क्रमे 65तमः पाठः अपि आरब्धोऽत्र भवति। सम्यक्। तर्हि तत्र पञ्चषष्टितमे अस्मिन् पाठे अग्रे किं कथयति ग्रन्थकारः तद्द्रष्टव्यं। कथयति अथ कवर्गीयान्ताः अनुदात्तेतः 240 इति। नाम कवर्गीयान्ताः ये भवन्ति तेषु अनुदात्तेतः, नाम इतः परं ये धातवः अस्माभिः पठ्यन्ते ते कवर्गीयान्ताः वर्तन्ते, ते च अनुदात्तेतः वर्तन्ते। कति इतः अग्रे 240 धातवः अस्माभिः अनुदात्तेतः पठिष्यन्ते इति भावः। सम्यक्। एतावता अस्माभिः आहत्य 74 धातवः भुवादिप्रकरणस्य पठिताः वर्तन्ते। इतः अग्रे 75तमः धातुः पठनीयः वर्तते। ततश्च 75तमाधातोः अग्रे 240 धातवः अनुदात्तेतः पठनीयः। नाम तदेव अनुदात्तेत्वस्य फलम् आत्मनेपदसंज्ञकस्य प्रत्ययस्य विधानम् अनुदात्तं यदात्मनेपदम् इति। अतः अधुना तत्र एधगतौ इति धातोः पठनवेलायां यत् आत्मनेपदत्वम् अस्माभिः पठितम्, अथवा एधगतौ इत्यतः आरभ्य 36 धातवः ये आत्मनेपदिनः पठिताः, तत्र आत्मनेपदप्रत्यये परतः तत्तल्लकारे या व्यवस्था अस्माभिः दृष्टा सा च समर्थव्या भविष्यति। तदा तां व्यवस्थाम् आश्रित्य वयम् इदानीम् आत्मनेपदरूपाणि अग्रे वदिष्यामः। समीचीनम्। तत्र व्याख्याता कथयति शुन्धशुद्धाविधिः मूले अवलोक्यता। आम्, शुन्धशुद्धाविधि एषः धातुस्तु लोकृश्लोकृद्रेकृध्रेकृ रेकृ सेकृ स्त्रेकृ स्रकि शकि त्रय शात् अकि अङ्कते शुन्धशुद्धौ इति क्व धातु? क्षन्तव्य अहमेव भ्रान्तः। अहं तु अग्रे गतः। एकः धातुः अवशिष्टः अस्ति खलु। सम्यक्। व्याख्यात्रे धन्यवादः। मम प्रमादः अपाकृतः येन। इतोपि कवर्गीयान्तानाम् अनुदात्ते ताम् आरम्भः न जातः वर्तते। ततः तत्र अन्तिमः एकः धातुः परस्मैपदेषु अवशिष्टः वर्तते, नाम ये परिगणिताः। अग्रे इतोपि परस्मैपदिनः आगमिष्यन्ति, परन्तु ये परिगणिताः सद्यः 38 तेषु अन्तिमः खलु अवशिष्टः सः कः? शुन्ध इति। शुन्धशुद्धौ अयम् अन्तिमः धातुः आदौ पठिष्यते, तदनन्तरम् अनुदात्ते ताम् आरम्भं करिष्यामः। अस्तु,
ब्राह्मणाय क्षन्तव्यः मम प्रमादः भवद्भिः क्षाम्यः अस्तु तर्हि शुन्ध इत्यस्य रूपाणि पठिष्यामः व्याख्याता कथयति शुन्धशुद्धौ इति कथयति अकर्मकोऽयं नाम अयम् अकर्मकः वर्तते धातुः मूले एकं क्रियापदं प्रदत्तं वर्तते शुन्धति नाम लटः एकं क्रियापदं दत्तं वर्तते तदेव शुन्ध लटिति पिशपि शुन्धति इति रूपं भवति एवं खलु व्याख्याता कथयति शुचिर्भवति इत्यर्थः शुन्धति नाम शुचिर्भवति इत्यर्थः शुचिः भवति इति कथयति ननु शुधिः इत्येवम् आम् अग्रे यः विचारः व्याख्यात्रार्थः तद्विषये पुनः पश्यामः आदौ लिङ्लकारं यावत् विधिलिङ्लकारं यावत् यानि रूपाणि भवन्ति तानि पश्यामः लट् शुन्धति शुन्धतः शुन्धन्ति शुन्धसि शुन्धथः शुन्धथः शुन्धामि शुन्धावः शुन्धामः एवं किल ततः तत्र लिटः एकं रूपं मूले प्रदत्तं वर्तते शुशुन्ध एवं खलु शुशुन्धः शुशुन्धतुः शुशुन्दुः शुशुन्धिव शुशुन्धथुः शुशुन्ध शुशुन्ध शुशुन्धिव शुशुन्धिम लुटि शुन्धिता शुन्धितारो शुन्धितारः शुन्धितासि शुन्धितास्थः शुन्धितास्थः शुन्धितास्मि शुन्धितास्वः शुन्धितास्मः ततः लृट् शुन्धिष्यति शुन्धिष्यतः शुन्धिष्यन्ति शुन्धिष्यसि शुन्धिष्यथः शुन्धिष्यथ शुन्धिष्यामि शुन्धिष्यावः शुन्धिष्यामः सम्यक् ततः तत्र लोट् शुन्धतु शुन्धतात् शुन्धतां शुन्धतां शुन्धन्तु शुन्धशुन्धतात् शुन्धतं शुन्धत शुन्धानि शुन्धाव शुन्धाम खलु लृटि शुन्धिष्यावः शुन्धिष्यावः शुन्धिष्यामः इति एव मया उक्तं स्यात् इति चिन्तयामि अस्तु अग्रे लङ् अशुन्धत् अशुन्धताम् अशुन्धन् अशुन्धः अशुन्धत्तम् अशुन्धत अशुन्धम् अशुन्धाव अशुन्धाम विधिलिङ् शुन्धेत् शुन्धेतां शुन्धेयुः शुन्धेः शुन्धेतं शुन्धेता शुन्धेता एवं शुन्धेयं शुन्धेव शुन्धेम इति विधिलिङ्गि आशीर्लिङ्गि कश्चन विशेषः अस्ति तं कथयति व्याख्याता तत्र ननु शुधि इत्येवम् इदित्वादेव अयं कुतः न पठितः एवं खलु नाम शुन्धति इत्यादिषु प्रयोगेषु मध्ये इकारः एव खलु अपेक्षितः भवते वा न वा नैव मध्ये नकारः एव खलु भवते अपेक्षितः अतः तत्र इदित्करणं करोति चेदपि इदितो नुं धातुः तस्मात् नुं लप्स्यते शुन्धति इत्यादीनि रूपाणि लप्स्यन्ते इति चेत् सत्यं परन्तु इदित्करणम् अस्य न विहितम् इत्यत्र प्रयोजनमस्ति किम् तत्र अनिदितां हरोपधायाः इति इत्यस्य आशीर्लिङ्गि प्रवृत्तिः न स्यात् इति आशीर्लिङ्गि प्रवृत्तिः स्यात् न स्यात् इति न स्यात् नाम नलोपः स्यात् यतोहि इदित्करणं यदि क्रियेत तर्हि अनिदिताम् इति प्रतिषेधवशात् तत्र नलोपः न स्यात् सम्यक् नलोपः अत्र अपेक्षितः यतोहि शुन्ध्यात् इति रूपं नापेक्षितम् इत्यादीनि रूपाणि नापेक्षितानि शुद्ध्यात् इत्यादीनि एव रूपाणि तत्र अपेक्षितानि अतः सम्यक् अतः एव तत्र कथयति तदेव ननु शुधिः इत्येवं शुधि इत्येवं शुधि इत्येवम् इददेवायं किम् अत्र नाम मया अवधानेन न दृष्टा पुनः तामेव पङ्क्तिं पठन्नस्मि ननु शुधि इत्येवम् इदित् एव अयम् एवमेव सम्यक् उक्तम् इत्येवम् इदित् एव अयं कुतः न पठितः इत्यतः नलोप इति मूले पश्यन्तु नलोपः शुद्ध्यात् नाम तद् अनिदितां हरुपधायाः इत्यनेन नकारलोपः अत्र विवक्षितः तदेव कथयति अग्रे
आशीर्लिङि अनिदिताम् इति नलोपे शुद्ध्यात् इति रूपम् इति। इदित्वे तु न लोपो न स्यात् इति भावः। इदित्करणं यदि कृतं तदा तु न लोपः न स्यादेव। अतः तदेव तत्र शुद्ध्यात् शुद्ध्यास्तां शुद्ध्यासुः शुद्ध्याः शुद्ध्यास्तं शुद्ध्यास्त शुद्ध्याः शुद्ध्यास्तं शुद्ध्यासं शुद्ध्यास्व शुद्ध्यास्म इति उत्तमपुरुषे च रूपाणि भवन्ति। सम्यक् इति आशीर्लिङि। इदानीं लुङि अशुन्धीत् अशुन्धिष्टाम् अशुन्धिष्टाम् अशुन्धिषुः मध्यमपुरुषे, अशुन्धीः अशुन्धिष्टम् अशुन्धिष्टा उत्तमपुरुषे, अशुन्धिषम् अशुन्धिषु अशुन्धिषम् अशुन्धिष्व अशुन्धिष्म इति इमानि उत्तमपुरुषे रूपाणि च ज्ञेयानि। ततः तत्र अग्रे एतावता नैव लृङ्लकारः अपि अवशिष्यते खलु। अशुन्धिष्यत् अशुन्धिष्यताम् अशुन्धिष्यन् अशुन्धिष्यः अशुन्धिष्यतम् अशुन्धिष्यत अशुन्धिष्यम् अशुन्धिष्याव अशुन्धिष्याम एवं लृङ्लकारे रूपाणि भवन्ति। इदानीं परस्मैपदसंज्ञकाः धातवः समाप्तिं सम्पन्नतां गताः। नाम अत्र ये परिगणिताः अग्रिमपरिगणने इतोपि परिगणयिष्यन्ते। अधुना तत्र आत्मनेपदस्य आरम्भः भविष्यति। तत्र कथयति अथ कवर्गीयान्ताः अनुदात्तेतः द्विचत्वारिंशत्। नाम इदानीं कवर्गीयान्ताः एव सर्वेपि धातवः पठिष्यन्ते। एते च सर्वेपि 32 धातवः वर्तन्ते आहत्य। तर्हि इदानीम् इतः अग्रे नाम तदेव एतमपि सम्मेल्य ये धातवः अस्माभिः 32 धातवः ये अग्रे पठनीयाः वर्तन्ते ते 32 धातवः तत्र तन्नाम आत्मनेपदिनः एव भविष्यन्ति। कुतः? यदि अनुदात्तेतः ते वर्तन्ते। अनुदात्तङ्गित आत्मनेपदं। सम्यक् अस्तु। तदेव अग्रे कथयति व्याख्याता अथ कवर्गीयान्ताः इत्यादि मूले उक्तमेव। तत्र विशेषः नास्ति। अतः व्याख्याता तत्र किमपि अधिकं न कथयन्नस्ति। साक्षात् धातुमादाय सः अग्रे प्रविशन् अस्ति। धातुः च अस्ति लोकृ इत्यन्तम् इति। लोकृ दर्शने व्याख्याता पुनः अग्रे कथयति स्पष्टं नाम अस्य रूपेषु तत्र तथा महाविशेषः यः कोऽपि नास्ति। नूतनं सूत्रं किमपि अत्र अपेक्षितमिति नास्ति। नाम रूपाणि पूर्वम् एधः बाध इत्यादिवदेव अत्र भवन्तः साधयितुं शक्नुवन्ति इति भावः। तर्हि वदामः रूपाणि एकवारं मूले तत्र आदौ लटः रूपं प्रदत्तं वर्तते लोकते। तर्हि कथं रूपाणि? लोकते लोकेते लोकन्ते लोकसे लोकेथे लोकध्वे लोके लोकावहे लोकामहे। सम्यक्। ततश्च तत्र नैव लिटः रूपम् अग्रे प्रदत्तं वर्तते एकं लुलोके एवं खलु। लोकलोक ए नाम तस्थाने इरेष आदेशः नैव एष् इति आदेशः। लोकलोक ए लोलोक ए चिग्रस्वादेशे इति बलात् तत्र लुलोक ए इति रूपं सिद्धं भवति। अतः लुलोके लुलोकाते लुलोकिरे लुलोकिषे लुलोकाथे लुलोकिध्वे लुलोके लुलोकिवहे लुलोकिमहे इति इमानि रूपाणि तत्र सिद्धानि भवन्ति लिटि। इदानीम् अत्रैव अग्रे लुटि यदि पश्यामः तत्र लोकिता लोकितारो लोकितारः लोकितास्थः इदानीम् आत्मनेपदत्वमस्ति खलु। लोकितासे लोकितासाथे लोकिताध्वे लोकिताहे लोकितास्वहे लोकितास्महे। सम्यक्। इदानीं लृटि लोकिष्यते लोकिष्येते लोकिष्यन्ते लोकिष्यसे लोकिष्येथे लोकिष्यध्वे लोकिष्ये लोकिष्यावहि वहे लोकिष्यामहे लोटि एवं खलु।
लोकतां लोकेतां लोकन्तां लोकस्व लोकेथां लोकध्वं लोकै लोकावहै लोकामहै लङ् अलोकत् अलोकत् अलोकेताम् एवं खलु लङि लङि अलोकत् अलोकेताम् अलोकन्त अलोकथाः अलोकेथाम् अलोकध्वम् अलोके अलोकावहि अलोकामहि सम्यक् इदानीम् आशीर्लिङ्गि एवं खलु नैव ततः पूर्वं विधिलिङ्गि लोकेत् लोकेयातां लोकेरन् लोकेः लोकेयाथां लोकेध्वं लोकेय लोके वहि लोकेमहि इदानीम् आशीर्लिङ्गि लोकिशिष्ट लोकिशीयासां लोकिशीध्वं लोकिशीय लोकिशी वहि लोकिशीमहि लुङि अलोकिष्ठ अलोकिषाताम् अलोकिषत अलोकिष्ठाः अलोकिषाथाम् अलोकिध्वम् अलोकिषे अलोकिष्वहि अलोकिष्महि एवं खलु अलोकिषि अलोकिष्वहि अलोकिष्महि इति उत्तमपुरुषे इदानीं लृणः रूपाणि अलोकिष्यत् अलोकिष्यताम् अलोकिष्यन् अलोकिष्यथाः अलोकिष्य पुनः वदामि अलोकिष्यत् अलोकिष्यत् अलोकिष्येताम् अलोकिष्यन्त नैव पुनः उच्यते अलोकिष्यत अलोकिष्येताम् अलोकिष्यन्त अलोकिष्यथाः अलोकिष्येताम् अलोकिष्यध्वम् अलोकिष्य अलोकिष्यावहे वहि अलोकिष्यामहि एवं रीत्या अस्य सर्वाणि रूपाणि अत्र भवन्ति सम्यक् इति लोकृ इति धातुः परन्तु ततः पूर्वं लोकृ इत्यन्तम् इति खलु पठितम् ततः पूर्वम् अन्यः अपि धातुः अस्ति खलु शीकृ इति अत्र पुनः अहं व्याख्यातारं पश्यन् अग्रे गतवान् अस्तु भवन्तः तदपि ज्ञातवन्तः एव स्युः यतोहि शीकृ इति धातोः विषये व्याख्यातरा किमपि न उक्तं लोकृ इति धातोः पूर्वं पञ्चसप्ततितमः धातुः पूर्वं वर्तते कः शीकृ इति तस्यापि रूपाणि एकवारं वदामि अहं तद् क्रमः अग्रे पृष्ठे जातः परन्तु भवन्तः गृहीष्यन्ति एव तदेव मया मूले अवधानं न कृतं व्याख्यातारं पश्यन्नेव तथा कृतवान् भवतु नाम शीकृ इत्यस्यापि वदामः रूपाणि कथं रूपाणि शीकते शीकेते शीकन्ते शीकसे शीकेथे शीकध्वे शीके शीकावहे शीकामहे ततः लिटि लिटः एकं रूपं दत्तं वर्तते किं पश्यन्तु मूले दत्तं वा शिशीके शिशीके शिशीकाते शिशीकिरे शिशीकिषे शिशीकाथे शिशीकिध्वे शिशीके शिशीकिषे शिशीके शिशीकिषे एवं खलु शिशीके शिशिकिवहे शिशिकिमहे एवं वा इत्येव वा अथवा लिटि तत्र कश्चन भेदः उत्तमपुरुषे किल शिशीके शिशीकाते शिशीकिरे शिशीकिषे शिशिकाथे शिशीकिध्वे शिशीके शिशिकिवहे शिशिकिमहे सम्यगेव अस्तु अग्रे प्रकृते लुटि व्याख्यायां तु नैव मूलग्रन्थे तु रूपद्वयमेव प्रदत्तं वर्तते ततः अत्र लुटि कथं शीकिता शीकितारो शीकितारः शीकितासे शीकितासाथे शीकिताध्वे शिकिताहे शिकितास्वहे शिकितास्महे अपि च कस्मिन् अर्थे अयं धातुः सेचनार्थे अस्ति इत्यपि स्मर्तव्यं ततः लृट् लकारे शिकिष्यते शिकिष्येते शिकिष्यन्ते शिकिष्यसे शिकिष्येथे शिकिष्यध्वे शिकिष्ये शिकिष्यावहे शिकिष्यामहे ततः अग्रे नाम लृट् लकारस्यापि रूपाणि जातानि इदानीं एवं खलु लिटः एव खलु मया उक्तानि इदानीं लोटः वक्तव्यानि शीकतां वा न वा
शीकतां शीकेतां शीकन्तां शीकस्व शीकेतां शीकध्वं शीकै शीकावहै शीकामहै इति एवं किल। लोकै लोकावहै लोकामहै इति तत्रापि एवमेव अवगन्तव्यानि। अस्तु, तदनन्तरं लङ्लकारः अशीकता एवं खलु, अशीकेतां बहुवचने अशीकन्त एवं किल। मध्यमपुरुषे अशीकथाः अशीकेताम् अशीकध्वम् अशीके अशीकावहि अशीकामहि एवं किल। विधिङ्लकारे शीकेत शीकेयातां शीकेरन् शीकेथाः शीकेयाथां शीकेध्वं शीके शीकावहि शीकेय शीकावहि शीकामहि। नैव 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 मया अशुद्धानि उक्तानि रूपाणि। लङ्लकारः खलु। पुनः अशीकत अशीकेताम् अशीकन्त अशीकथाः अशीकेथाम् अशीकध्वम् अशीके अशीकावहि अशीकामहि। अधुना सम्यक् आगतानि। आशीलिङ्गे शीकिशीष्ट शीकिशीयास्तां शीकिशीरन् शीकिशीष्ठाः शीकिशीयास्तां शीकिशीध्वं शीकिशीय शीकिशीवहि शीकिशीमहि इति। ततः आशीर्लिङ्लकारोपि सम्पन्नः लुङ्लकारः। लुङि तत्र अशीकिष्ट किल। अशीकिष्ट अशीकिषाताम् अशीकिषत अशीकिष्ठाः अशीकिषाताम् अशीकिषाताम् अशीकिध्वम् अशीकिषि अशीकिष्वहि अशीकिष्महि एवं किल। लृङ्लकारे अशीकिष्यत अशीकिष्येताम् अशीकिष्यन्त अशीकिषेः अशीकिष्यथाः अशीकिष्येथाम् अशीकिष्यध्वम् अशीकिष्यम् अशीकिष्याव अशीकिष्याम। एवञ्च विधिङ्लकारे रूपाणि अत्र भवन्ति। एतदनन्तरं व्याख्याता तत्र लोकृधातोः चर्चा आरब्धा वर्तते। अथ कवर्गीयान्तः इत्यादि लोकृ इत्यन्तं स्पष्टं शीकृ इति आरभ्य लोकृ इति धातों यावत् विषयः स्पष्टः सरल एव च वर्तते। भवतु नाम इति धातुद्वयं पठितम् अस्माभिः। इदानीम् अत्र तृतीयं धातुं प्रति आहत्य सप्तसप्ततितमः यः धातुः वर्तते तं धातुं प्रति गच्छामः। तत्र किमुच्यते इत्यपि पश्यामः। इति चेत् अग्रे कथयति व्याख्याता श्लोकृ इति अयमपि तालव्याधिः एव वर्तते। नाम शकारः अत्र आदौ वर्तते। इतः पूर्वं धातुद्वयं पठितं खलु। शीकृ इति रिदित् सह धातुः तालव्याधिः। तदनन्तरं लोकृ इति एवं खलु, सः दन्त्यादिः लकारादिः ककारान्तश्च। अपि च तत्र शीकृ इति धातोः विषये उक्तं खलु पूर्वं। किं दन्त्यादिः इत्येके खलु। नाम सीकृ नाम सकारादिः अपि अस्ति अयम् इति एकेन इति केचन कथयन्ति। अस्तु, अधुना श्लोकृ इति धातुः आरभ्यते। कथयति श्लोकृ इति सङ्घातशब्दं व्याचष्टे नाम सङ्घातशब्दस्य व्याख्यानं करोति इति। ग्रन्थ इति नाम सङ्घातार्थे अयं धातुः उक्तः खलु श्लोकृ इति धातुः। अतः ग्रन्थे इति कथयति ननु वाक्यसमुदायात्मकस्य ग्रन्थस्य अक्रियात्वात् कथं धात्वर्थत्वम् इति आशङ्क्य आह। ग्रन्थः वाक्यसमुदायरूपः यः ग्रन्थः तस्य क्रियात्वं कथं चेत् कः तत्र उक्तं सचेहेति। किं कथयति मूले पश्यन्तु। स च इह ग्रथ्यमानस्य व्यापारो ग्रन्थितुर्वा इति कथयति। ग्रन्थनं ग्रन्थः व्याख्यातारं पश्यामः। ग्रन्थनं ग्रन्थः सङ्घीभावः सङ्घीकरणं वा। सङ्घीभावः नाम समूहीभावः अथवा समूहीकरणं वा। तत्र सङ्घीभवनं सङ्घनिष्ठं। सङ्घीभवनं कस्मिन् भवति? सङ्घे भवति नाम समूहे भवति। सङ्घीकरणं तु सङ्घीकर्तृनिष्ठं नाम समूहीकरणं यद्भवति तत्
सङ्घीकर्ता यः वर्तते, सङ्घीकरोति यः, तस्मिन् भवति। कथयति सङ्घीभवनार्थकत्वे अकर्मकः, नाम अयं धातुः सङ्घीभवनार्थकत्वे अकर्मकः भवति। सङ्घीकरणार्थत्वे सकर्मकः इत्यर्थः। एवं किल? सकर्मकोऽपि वर्तते अकर्मकोऽपि वर्तते, अर्थभेदेन धातोरर्थान्तरे वृत्तेः इति खलु उच्यते। धात्वर्थेनोपसङ्ग्रहात् प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया इति तत्र तत्र मध्ये मध्ये अस्माभिः कारिका चर्च्यते एव। अतः अत्रापि एवम् अर्थभेदद्वारा सकर्मकत्वम् अकर्मकत्वं च अस्य धातोः वर्तते। तदेव मूले उक्तं किं स च इह ग्रथ्यमानस्य व्यापारः ग्रथितुर्वा इति। नाम यः ग्रथ्यमानः वर्तते, ग्रन्थविशेषः, एवं खलु, तदीयः व्यापारः अथवा ग्रन्थनस्य कर्ता यः वर्तते तस्य वा व्यापारः, नाम तस्य वा क्रिया, एवं खलु, विवक्षिता वर्तते इति भावः। तर्हि तदेव मूले अपि उक्तम्। आद्ये अकर्मकः, द्वितीये सकर्मकः, नाम प्रथमे अर्थे तु अकर्मकत्वम् अस्य भवति, द्वितीये अर्थे च अकर्मकत्वम् अस्य भवति। अतः श्लोकते इति अस्ति खलु, मूले एकं क्रियापदं प्रदत्तं वर्तते, तत्र कथयति सङ्घीभवति, सङ्घीकरोति इति वा। सङ्घो नाम समूहः, समूही भवति, सम्यक्, अथवा समूहीकरोति, सङ्घीकरोति इति वा अर्थः। आं, तर्हि रूपाणि कथं श्लोकते श्लोकेते श्लोकन्ते श्लोकसे श्लोकेथे श्लोकद्वे श्लोके श्लोकावहे श्लोकामहे। तत्र लिटि शुश्लोके शुश्लोकाते शुश्लोकिरे शुश्लोकिषे शुश्लोकाथे शुश्लोकिद्वे शुश्लोके शुश्लोकिवहे शुश्लोकिमहे, एवं खलु। लुटि श्लोकिता श्लोकितारो श्लोकितारः श्लोकितासे श्लोकितासाथे श्लोकिताद्वे श्लोकिताहे श्लोकितास्वहे श्लोकितास्महे। लृटि श्लोकिष्यते श्लोकिष्येते श्लोकिष्यन्ते श्लोकिष्यसे श्लोकिष्येथे श्लोकिष्यद्वे श्लोकिष्ये श्लोकिष्यावहे श्लोकिष्यामहे। ततः लोटि श्लोकतां श्लोकेतां श्लोकन्तां श्लोकस्व श्लोकेथां श्लोकध्वं श्लोकै श्लोकावहै श्लोकामहै। लङि अश्लोकता अश्लोकेताम् अश्लोकन्त अश्लोकथाः अश्लोकेथाम् अश्लोकध्वम् अश्लोके अश्लोकावहि अश्लोकामहि। लिङि श्लोकेत श्लोकेयातां श्लोकेरन् श्लोकेथाः श्लोकेयाथां श्लोकेध्वं श्लोकै श्लोकेय श्लोकावहि श्लोके वहि श्लोकेमहि। आशीर्लिङि श्लोकिशिष्ट श्लोकिशीयास्तां श्लोकिशीरन् श्लोकिशिष्ठाः श्लोकिशीयास्थां श्लोकिशीध्वं श्लोकिशीय श्लोकिशीवहि श्लोकिशीमहि। लुङि अश्लोकिष्ट अश्लोकिषाताम् अश्लोकिषत अश्लोकिष्ठाः अश्लोकिषाथाम् अश्लोकिध्वम् अश्लोकिषि अश्लोकिष्वहि अश्लोकिष्महि। लृङि अश्लोकिष्यत अश्लोकिष्येताम् अश्लोकिष्यन्त अश्लोकिष्यथाः अश्लोकिष्येथाम् अश्लोकिष्यध्वम् अश्लोकिष्ये अश्लोकिष्यावहि अश्लोकिष्यामहि। सम्यक्। इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे द्रेकृ ध्रेकृ शब्दोत्साहयोः इति धातुद्वयमस्ति। रिदित् रिदित्करणस्य फलं तु अस्माभिः ज्ञायते एव।
नाग्लोपिशा स्फुरिताम् इति सूत्रस्य प्रवृत्तिः। सम्यक्। आं किं कथयति द्रेकृ ध्रेकृ शब्दोत्साहयोः शब्दनं शब्दः एवं खलु शब्दकरणार्थे अयम् एतद्धातुद्वयम् अपि च उत्साहयोः इत्यपि उत्साहकरणे चापि एतद्धातुद्वयम् कथयति उत्साहविषयमूलेव कथयति उत्साहो वृद्धिः औद्धत्यञ्च उत्साहः यः भवति सः वृद्धिः इत्युच्यते अथवा औद्धत्यम् एवं खलु तत्र उद्धत्वं नाम तदेव वर्धनविशेषः एव वृद्धिः तु ज्ञायते एव मानवः औद्धत्वम् इति खलु उक्तं तर्हि तस्य साक्षात् पर्यायशब्दः नाम उद्धतः अविनीतम् एवमेव अविनीतः यः अस्ति विनीतभावरहितः यः वैनित्यं यस्मिन् नास्ति इति भावः एच इति मूले कथयति कस्मिन् विषये कथयति अग्रे एजिघ्रस्वादेशिति ह्रस्वः आम् एषः लिटः सम्बन्धः अत्र वर्तते अस्तु वयमादौ द्रेकृ इति धातोः लटिरूपाणि वदामः द्रेकते द्रेक्यते द्रेकन्ते द्रेकसे द्रेक्यते द्रेकध्वे द्रेके द्रेकावहे द्रेकामहे ततः लिटः विषये कथयन्नस्ति अग्रे पश्यन्तु न इतः पूर्वम् उक्तवान् किं नैव अग्रेव कथयन्नस्ति किम् एच इघ्रस्वादेशे इति ह्रस्वः एतेन नाम लिटि कथं प्रक्रिया द्रेक ए देद्रेक ए दीद्रेक ए नाम एकारस्य इकारः ह्रस्वः कुतः इकारस्तु ह्रस्वः न भवत्येव एकारस्य नाम एकारस्य ह्रस्वाभावः एव भवति इति कृत्वा एच इघ्रस्वादेशे इत्यनेन सूत्रेण तत्र ह्रस्वः भवति इति भावः सम्यक् अतः दिद्रेके दिद्रेकाते दिद्रेकिरे दिद्रेके दिद्रेकिषे दिद्रेके दिद्रेकाते इत्येव खलु आम् दिद्रेकिरे दिद्रेकिषे दिद्रेकाथे दिद्रेकिध्वे दिद्रेके दिद्रेकिवहे दिद्रेकिमहे एवं किल ततः अग्रे लुटि कथं द्रेकिता द्रेकितारौ द्रेकितारः द्रेकितासे द्रेकितासाथे द्रेकिताध्वे द्रेकिताहे द्रेकितास्व द्रेकिताहे एवं द्रेकिताहे द्रेकितास्वहे द्रेकितास्महे लोटि लृटि द्रेकिष्यते द्रेकिष्येते द्रेकिष्यन्ते द्रेकिष्यसे द्रेकिष्येथे द्रेकिष्यध्वे द्रेकिष्ये द्रेकिष्यावहे द्रेकिष्यामहे लोटि द्रेकतां द्रेक्यतां द्रेकन्तां द्रेकस्व द्रेक्यतां द्रेकध्वं द्रेकै द्रेकावहै द्रेकामहै लङि अद्रेकता अद्रेक्यताम् अद्रेकन्त अद्रेकथाः अद्रेक्यताम् अद्रेकध्वम् अद्रेके अद्रेकावहि अद्रेकामहि विधिलिङि द्रेकेत द्रेकेयातां द्रेकेरन् द्रेकेथाः द्रेकेयाथां द्रेकेध्वं द्रेकेया द्रेकेवहि द्रेकेमहि आशीर्लिङि द्रेकिशिष्ट द्रेकिशीयास्तां द्रेकिशीरन् द्रेकिशिष्ठाः द्रेकिशीयास्थां द्रेकिशीध्वं द्रेकिशीय द्रेकिशीवहि द्रेकिशीमहि लुङि अद्रेकिष्ट अद्रेकिषाताम् अद्रेकिषत अद्रेकिष्ठाः अद्रेकिषाथाम् अद्रेकिध्वम् अद्रेकिषि अद्रेकिष्वहि अद्रेकिष्महि लृङि अद्रेकिष्यत
अद्रेकिष्यत अद्रेकिष्यताम् अद्रेकिष्यन्त अद्रेकिष्यथाः अद्रेकिष्येथाम् अद्रेकिष्येताम् द्विवचने कथं रूपम् अद्रेकिष्यता इति भवति खलु द्विवचने आतोगितः इति भवति वा इति किञ्चित् विस्मरणमेव जायमानमस्ति कथं प्रक्रिया भ्रमः चेत् शोधनं कर्तव्यमेव तत्र लृङ्लकारे अद्रेकिष्येताम् एवम् एवम् एवं भविष्यत्येव अद्रेकिष्येताम् अद्रेकिष्येत् अतः मया गतक्रियापदेषु अपि दोषः आचरितश्चेत् परिष्करणीयः इत्येव भवतु तर्हि मध्यमपुरुषः अद्रेकिष्यथाः अद्रेकिष्येथाम् अद्रेकिष्यध्वम् अद्रेकिष्ये अद्रेकिष्ये अद्रेकिष्यावहि अद्रेकिष्यामहि इति सम्यक् इति द्रेक् अग्रे ध्रेक् इति धातुः वर्तते तत्रापि एचिघ्रस्वादेशे इत्यनेन ह्रस्वः भविष्यति लिटि लटि तु ध्रेकते ध्रेकेते ध्रेकन्ते ध्रेकसे ध्रेकेथे ध्रेकध्वे ध्रेके ध्रेकावहे ध्रेकामहे सम्यक् लिटि दिध्रेके दिध्रेकिवहे अभ्यासकार्यं कृत्वा धकारस्य धकारत्वेन श्रवणं भवति एवं खलु पुनः वदामि दिध्रेके दिध्रेकाते दिध्रेकिरे दिध्रेकिषे दिध्रेकाथे दिध्रेकिध्वे दिध्रेके दिध्रेकिवहे दिध्रेकिमहे ततः तत्र व्याख्यात्रा सह विषयः इतोपि स्पष्टीकरणाय उक्तः नाम पश्यन्तु मूले एच् इति लिटि एषि द्वित्वे हलादिशेषे देद्रेक इति स्थिते अस्य अभ्यासे एकारस्य ह्रस्वो भवन् एज् इघ्रस्वादेशे इति इकारो भवति इत्यर्थः अस्याः पङ्क्तेः अर्थः अस्माभिः कृतः पूर्वमेव व्याख्यायां पङ्क्तिः न पठिता परन्तु उक्तः विषयः मूलमादाय समन्वयीकृतः अस्तु लुट् कस्य ध्रेकधातुः ध्रेकिता ध्रेकितारो ध्रेकितारः ध्रेकितासे ध्रेकितासाथे ध्रेकिताध्वे ध्रेकिताहे ध्रेकितास्वहे ध्रेकितास्महे ध्रेकिष्यते ध्रेकिष्येते ध्रेकिष्यन्ते ध्रेकिष्यसे ध्रेकिष्येथे ध्रेकिष्यध्वे ध्रेकिष्ये ध्रेकिष्यावहे ध्रेकिष्यामहे ध्रेकतां ध्रेकेताम् अत्रापि एकारः एव श्रूयते खलु मध्ये ध्रेकतां ध्रेकेतां ध्रेकन्तां ध्रेकस्व ध्रेकेतां ध्रेकध्वं ध्रेके ध्रेकै ध्रेकावहै ध्रेकामहै सम्यक् ततः लङ् अध्रेकता अध्रेकेताम् अध्रेकन्ता अध्रेकथाः अध्रेकेताम् अध्रेकध्वम् अध्रेके अध्रेकावहे अध्रेकामहे नैव अध्रेकावहि अध्रेकामहि यतोहि ङिल्लकारः अतः एत्वं न भविष्यति भवतु अग्रे लि ध्रेकेत ध्रेकेयातां ध्रेके रन् ध्रेकेथाः ध्रेकेयाथां ध्रेकेध्वं ध्रेकेय ध्रेकेवहि ध्रेकेमहि आशनि ध्रेकिशिष्ट ध्रेकिषीयास्तां ध्रेकिषीरन् ध्रेकिशिष्ठाः ध्रेकिषीयास्तां ध्रेकिषीध्वं ध्रेकिषीय ध्रेकिषीवहि ध्रेकिषीमहि सम्यक् ततः आशीर्लिङ्गः अनन्तरं लुङ् अध्रेकिष्ट अध्रेकिषाताम् अध्रेकिषत अध्रेकिष्ठाः अध्रेकिषाथाम् अध्रेकिड्ध्वम् अध्रेकिषि अध्रेकिष्वहि अध्रेकिष्महि लृङि अध्रेकिष्यत अध्रेकिष्येताम् अध्रेकिष्यन्त अध्रेकिष्यथाः अध्रेकिष्यथाः अध्रेकिष्यथाम् अध्रेकिष्यध्वम् अध्रेकिष्ये अध्रेकिष्यावहे अध्रेकिष्यावहि अध्रेकिष्यामहि सम्यक् इति ध्रेकधातोः रूपाणि अपि दृष्टानि अग्रे धातुः वर्तते रेकृ मूले कथयति रेकृ शङ्कायाम् अशीतितमः धातुः एवं खलु
रेकृशङ्कायां रेकते रेक्यते रेकन्ते रेखते रेख्यते रेकध्वे रेके रेकावहे रेकामहे व्याख्यातकथिति शङ्का संशयः आक्षेपो वा लिटि रिरेके एवं खलु एजघ्रस्वादेशे इति बलेन ह्रस्वः भविष्यति किल अतः रिरेके रिरेकाते रिरेकिरे रिरेकिषे रिरेकाथे रिरेकिध्वे रिरेके रिरेकिवहे रिरेकिमहे लुट् रेकिता रेकितारो रेकितारः रेकितासे रेकितासाथे रेकिताध्वे रेकिताहे रेकितास्वहे रेकितास्महे लृट् रेकिष्यते रेकिष्येते रेकिष्यन्ते रेकिष्यसे रेकिष्येथे रेकिष्यध्वे रेकिष्ये रेकिष्यावहे रेकिष्यामहे लोट् रेकतां रेकेतां रेकन्तां रेकथाः रेकस्व रेकेथां रेकध्वं रेकै रेकावहै रेकामहै लङ् अरेकता अरेकेताम् अरेकन्त अरेकथाः अरेकेथाम् अरेकध्वम् अरेकै नैव अरेके अरेकावहि अरेकामहि आशीर्लिङ् नैव विधिलिङ् रेकेत रेकेयातां रेकेरन् रेकेथाः रेकेयाथां रेकेध्वं रेकै रेकेय रेकेवहि रेकेमहि आशीर्लिङ् रेकिशीष्ट रेकिशीयास्तां रेकिशीरन् रेकिशीष्ठाः रेकिशीयास्थां रेकिशीध्वं रेकिशीय रेकिशीवहि रेकिशीमहि सम्यक् ततः आशीर्लिङ्गीदं सिद्धं खलु लुङ् अरेकिष्ट अरेकिषाताम् अरेकिषत अरेकिष्ठाः अरेकिषाथाम् अरेकिढ्वम् अरेकिषि अरेकिष्वहि अरेकिष्महि ततः अग्रे आशीर्लिङ्गः अनन्तरं लुङ् एवं खलु अरेकिष्ट अरेकिषाताम् अरेकिषत अरेकिष्ठाः अरेकिषाथाम् अरेकिढ्वम् अरेकिषि अरेकिष्वहि अरेकिष्महि लृङ् अरेकिष्यत अरेकिष्येताम् अरेकिष्यन्त अरेकिष्यथाः अरेकिष्यथाः अरेकिष्याथाम् अरेकिष्येथाम् अरेकिष्यध्वम् अरेकिष्ये अरेकिष्यावहि अरेकिष्यामहि सम्यक् इति लृङ्लकारः व्याख्याता कथयति शीघ्रसेचन इत्यारभ्य एतत्पर्यन्ताः रिदितः इति एवं खलु शीघ्रसेचन इत्यारभ्य एतत्पर्यन्ताः नाम रेकृपर्यन्ताः इति वा तथा नास्ति खलु सेकृ स्रेकृ इति धातुद्वयमितोपि रिदित्वेन दृश्यमानमस्ति खलु अतः एषा पङ्क्तिः या अस्ति का पङ्क्तिः शीघ्रसेचन नाम व्याख्यायां शीघ्रसेचन इत्यारभ्य एतत्पर्यन्ताः रिदितः इति सेकृधातोः पठनात् पूर्वं वा अथवा पठनानन्तरं वा स्रेकृ इति धातोः पठनानन्तरं वा एषा पङ्क्तिः युज्यते इति अहं चिन्तयामि अस्तु कथयति अग्रे आद्यौ एकारमध्यौ रिदितौ सेकृ स्रेकृ एवं खलु इतरे त्रयः ऋदुपदाः इदितः अदुपदाः रिदितः क्व केषां विषये कथयन् अस्ति एषः शीघ्र इत्यतः आरभ्य एवं खलु अस्तु अस्तु आद्यौ एकारमध्यौ रिदितौ शीघ्र इत्यारभ्य इति कथयति खलु इत्यारभ्य एतत्पर्यन्ताः रिदितः इति कथयति खलु परन्तु भोः शीघ्र इति तु एकारमध्योऽपि नास्ति न च अदुपदः वर्तते किं कथयन् अस्ति आम्
अग्रे पश्यतु लोकृ इत्यपि एकारमध्योपि नास्ति अदुपदोपि नास्ति। अग्रे किमपि इतोपि उक्तवान् अस्ति। आमां तत्र त्रयः दन्त्याजयः इति त्रयः दन्त्यादयः तत्तु अग्रिमः विषयः आरब्धः। अस्तु एतस्याः एव पङ्क्तेः समन्वयनं पश्यामः। नाम व्याख्यात्रा सेकृ इति विलिख्य आद्यौ एकारमध्यौ रिदितौ इति कथयन्नस्ति खलु। नाम तर्हि आद्यौ कौ ग्राह्यौ नाम शीकृ इत्यतः आरभ्य खलु एषः चर्चाम् आरब्धवान् अस्ति वा न वा। तर्हि शीकृ न तु एकारमध्यः वर्तते अग्रे कथयति इतरे त्रयः अदुपधः। अस्तु तत्तु पश्यामः। आद्यौ एकारमध्यः वर्तते वा एकारमध्यौ स्तः वा इति शीकृ नास्ति, लोकृ नास्ति, श्लोकृ नास्ति। शीकृ तु ईकारमध्यः अस्ति। लोकृ श्लोकृ इति तु ओकारमध्यः वर्तते। सम्यक्। तदनन्तरं द्रेकृ ध्रेकृ इत्येतद्द्वयं तु एकारमध्यस्थत्वं भजते। सम्यक्। रेकृ इत्यपि एकारमध्यस्थत्वं भजते। सम्यक्। सेकृ स्रेकृ इत्यपि भजते। एवं खलु। स्रकि श्रकि श्लकि गतौ अथवा इतः अग्रे नाम स्रेकृ इत्यतः अग्रे ये पञ्चधातवः पठिताः खलु स्रेकृ स्रेकृ स्रकि श्रकि श्लकि एते पञ्चधातवः ये सन्ति एतेषां विषये कथयन् अस्ति। किम् आद्यौ एकारमध्यौ रिदितौ। आम् अधुना स्पष्टः मम स्पष्टः अधुना विषयः। शीकृ सेचने इत्यारभ्य एतत्पर्यन्ताः रिदितः। एतत्पर्यन्ताः नाम रेकृ इति धातुपर्यन्ताः। सम्यक् सम्यक्। नाम शीकृधातुः पञ्चसप्ततितमः खलु। रेकृधातुः अशीतितमः। कति धातवः जाताः? पञ्चसप्ततिः षट्सप्ततिः अष्टसप्ततिः नवसप्ततिः अशीतिः। एवं खलु। नैव अशीतिः षट् धातवः जाताः। तर्हि शीकृ इत्यतः आरभ्य रेकृ एतावत्पर्यन्तः रिदितः वर्तन्ते इति व्याख्यातुः अस्य वाक्यस्य अभिप्रायः। कस्य वाक्यस्य? शीकृसेचने इत्यारभ्य एतत्पर्यन्तः रिदितः इत्यस्य वाक्यस्य। सम्यक्। अग्रे सेकृ इत्यतः पुनः अग्रे कथयन्नस्ति। सेकृ इत्यतः आरभ्य पञ्चधातवः अग्रे पठिताः खलु। सेकृ स्रेकृ स्रकि श्रकि श्लकि तत्र कथयन्नस्ति आद्यौ एकारमध्यौ रिदितौ। सम्यक्। नाम स्रेकृ स्रेकृ इति अनयोः मध्ये एकारः वर्तते। रिदितौ च एतौ स्तः। समीचीनम्। अग्रे इतरे त्रयः अदुपधाः इतितः नाम अन्ये ये सन्ति यथा श्रकि श्लकि स्रकि श्रकि श्लकि एते अदुपधाः वर्तन्ते। रिदितश्च वर्तन्ते। सम्यक्। इदानीं स्पष्टता जाता। मम एव किञ्चित् आरम्भे भ्रान्तिः जाता आसीत्। तत्र अस्तु एतान् धातून् प्रति अपि आगच्छामः। परन्तु एतावता अस्माभिः रेकृ इति धातुं यावत् रूपाणि उक्तानि सन्ति खलु। ततः अग्रे स्रेकृ इत्यतः अग्रे धातुः ग्राह्यः वर्तते। तत्र कथयति अग्रे इतोपि त्रयः दन्त्यादयः पञ्चसु आद्यास्त्रयः इत्यर्थः। नाम एते पञ्च सन्ति खलु मूले के स्रेकृ स्रेकृ स्रकि श्रकि श्लकि एते ये पञ्च वर्तन्ते। एतेषु ये आद्याः त्रयः वर्तन्ते के स्रेकृ सेकृ स्रेकृ स्रकि एते दन्त्यादयः। नाम एतेषाम् आद्यः वर्णः दन्ते सकारो भवति इति भावः। सम्यक्। अग्रे च एतेषां विषये एव उक्तवान्। नैव अग्रे उक्तवान् मूले पश्यन्तु द्वौ तालव्यादि नाम श्रकि श्लकि इत्येतद् धातुद्वयं यद् वर्तते
तयोः तालव्यादित्वं वर्तते नाम तत्र शकारः तालव्यादिः भवति तालव्यः आदिः भवति अशोपदेशत्वान्नशः इति अग्रे कथयति सेकृधातोः परिदासान्नशोपदेशत्वम् इति खलु नाम तस्य पूर्वं परिदासः निषेधः उक्तः वर्तते कारिका पठिता आसीत् खलु अतः षत्वं न भवति लिट्यादिषु इति भावः सम्यक् तद् अग्रे वक्ष्यते अशोपदेशत्वान्नशत्वम् इति एतं विषयं सेकृ इति धातोः लिटः सन्दर्भे पठिष्यामः भवतु तर्हि सद्यः स्रेकृ इति धातोः लटः आरभ्य विमर्शं रूपाणि कथयितुम् आरभामहे इति चेत् अत्र सेकृ इति धातुं स्वीकुर्मः ऋवर्णस्य इति संज्ञा भवति लोपः भवति अपि च कस्मिन् गत्यर्थकाः एते सन्ति धातवः इत्यपि स्मर्तव्यम् सेकते सेकेते सेकन्ते सेकसे सेकेथे सेकद्वे सेके सेकावहे सेकामहे लिटि तदेव सेक ए सेक ए ह्रस्वः एचिघ्रस्वादेशे सिसेक ए अत्र आदेशप्रत्ययोः इति न भवति कुतः यतोहि शोपदेशः अयं धातुः नास्ति अत्र सकारः यः वर्तते सः कस्यचित् स्थाने आदेशत्वेन न लब्धः वर्तते अतः षत्वमपि अत्र न भवति तदेव उक्तं मूले अशोपदेशत्वान्नशः इति सम्यक् अत्र व्याख्याता कथयति सेकृधातोः परिदासान्नशोपदेशत्वं द्वितीयतृतीययोस्तु दन्त्याच परकसादित्वाभावान्नशोपदेशत्वं द्वितीयः नाम स्रक् अपि च श्रक् अनयोः अपि शोपदेशत्वं नास्ति नैव स्रेक् अपि च स्रक् अनयोः अपि शोपदेशत्वं नास्ति कुतः दन्त्याच परकसादित्वाभावात् नाम प्रकृते स्रेक् इत्यत्र स्रक् इत्यत्र च सादित्वमस्ति परन्तु दन्त्यवर्णः सकारात् परतः नास्ति न च अचवर्णः एव सकारात् परतः वर्तते सकारात् परतः तु रेफः वर्तते सेकृ इति पूर्वं निषेधकोटो परिगणितः एव अतः सोऽपि शोपदेशः न भवति त्रयोऽपि एते धातवः शोपदेशाः न भवन्ति अतः षत्वम् अत्र नैव शङ्क्यम् इति भावः तदेव कथयति ततश्च सकारस्य आदेशसकारत्वाभावान् नषत्वमिति भावः नाम आदेशभूतः एव अत्रत्यः सकारः नास्ति अतः षत्वमपि न भवति सम्यक् एचिघ्रस्वादेशे इति अभिप्रेत्य आह सिसेक इत्यादि सम्यक् तर्हि सिसेक इति रूपम् अन्यानि रूपाणि कथं लिटि सिसेक सिसेके एवं खलु सिसेके सिसेकाते सिसेकिरे सिसेकिषे सिसेकाथे सिसेकिद्वे सिसेके सिसेकिवहे सिसेकिमहे लुट् सेकिता सेकितारो सेकितारः सेकितासे सेकितासाथे सेकिताद्वे सेकिताहे सेकितास्वहे सेकितास्महे लृट् सेकिष्यते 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 सेकिष्येते सेकिष्यन्ते सेकिष्यसे सेकिष्यथे सेकिष्येथे सेकिष्यध्वे सेकिष्ये सेकिष्यावहे सेकिष्यामहे लोट् सेकतां सेकेतां सेकन्तां सेकस्व सेकेतां सेकध्वं सेकै सेकावहै सेकामहै लृट् सेकिष्यते सेकिष्यते सेकिष्यन्ते सेकिष्यसे सेकिष्ये लङ् लङ् लोटः अनन्तरं लङ् कथम् असेकता असेकेताम् असेकन्त असेकथाः असेकेथाम् असेकध्वम् असेके असेकावहि असेकामहि लिङ् सेकेत सेकेयातां सेकेतं सेकेथाः सेकेयाथां सेकेध्वं सेकेय सेकेवहि सेकेमहि आश्रिलिङ् सेकिशीष्ट सेकिशीयास्तां सेकिशीध्वं सेकिशीरन् सेकिशीष्ठाः सेकिशीयास्थां सेकिशीध्वं सेकिशीय सेकिशीवहि सेकिशीमहि लुङ् असेकिष्ट
किष्ट असे किषाताम् असे किषत असे किष्ठाः असे किषाथाम् असे किड्ध्वम् असे किषि असे किष्वहि असे किष्महि लृङ् असे किष्यत असे किष्येताम् असे किष्यन्त असे किष्यथाः असे किष्येथाम् असे किष्यध्वम् असे किष्ये असे किष्य असे किष्यावहि असे किष्यामहि इति सेकृधातोः रूपाणि सम्यक् अग्रे स्रकि स्रेक्रि इति धातोः रूपाणि वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव धातौ उपसंह्रियते अत्रैव वयं मङ्गलं कुर्मः श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं दोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च भ्वादिप्रकरणस्यास्य अस्माकं क्रमे पञ्चषष्टितमः पाठः सम्पन्नताङ्गतः नमः सर्वेभ्यः श्रोतृभ्यः।